नमो नमः सर्वेभ्यः मित्रेभ्यः शुभ संध्या। अधुना अहम् किञ्चित् वक्तुकामः अस्मि। ग्रामांचले ग्रामीणक्षेत्रे पार्वती पूजा विषये दुर्गा पूजा तु एव भिन्ना अस्ति, पार्वती पूजा एव एका अनन्या पूजा भवति, यस्मिन् अवसरे यस्मिन् पर्वणि स्त्रियः किमपि न खादन्ति, जलं पिबन्ति सम्पूर्णेऽस्मिन् दिने। ताः पतिव्रताः स्त्रियः पार्वतीं पूजयन्ति, मनसा स्मरन्ति, भजनं गायन्ति, हवनादिकं कुर्वन्ति। मुख्यं लक्ष्यं भवति यत् तासां पतिदेवताः पार्वत्याः मातुः कृपया निरोगाः स्वस्थाः बुद्धिमन्तः प्रज्ञावन्तः आयुष्मन्तः भवन्तु इति। अस्मिन् व्रते रात्रौ कुत्रचित् महिलाः पार्वतीं किमपि समर्प्य सामान्यतया फलादिकम् आहाररूपेण स्वीकुर्वन्ति, कुत्रचित् किमपि न खादन्ति निर्जलम्। इदं पर्व उत्कलप्रान्ते बालितृतीया पर्वनाम्ना एव प्रसिद्धम् अस्ति। सेप्टेम्बर् मासस्य गणेशपूजावसरे एव इदं पर्व मान्यते, पाल्यते एव, अनुष्ठीयते भक्तैः स्त्रीजनैः, साध्वीस्त्रीजनैः एव गणेशपूजावसरे गणेशपूजायाः एकस्मात् दिनात् पूर्वं गणेशपूजा यदा भवति तस्याः पूजायाः एकदिवसात् पूर्वम् एव बालितृतीया एव आयुज्यते। तृतीया तिथौ एव आयोजनस्य कारणात् तृतीया नाम्ना एव ख्याता पर्वख्यातं। बाली इति एतदर्थम् उच्यते, बालुका इत्यस्य अपभ्रंशः बाली वर्तते। जनाः स्त्रीजनाः बालुकाभिः मूर्तिः निर्माय स्नानसमये सम्पूज्य एव आगच्छन्ति, गृहे अपि पूजयन्ति। स्नानसमये बालुकाभिः मूर्तयः
रचयित्वा ताः गृहं प्रत्यावर्तन्ते, तत्र पूजादिकं कृत्वा. गृहेपि वर्तते पूजा, परन्तु तत्र तडागस्य समीपे एव मृत्तिकाभिः किमपि निर्माय ते आगच्छन्ति. मूर्तिः पार्वती, पार्वत्यै मातुः मूर्तिः एव संरच्य पुष्पादिकं समर्प्य भोगादिकं समर्प्य फलादिकं यत्किमपि भवति आगच्छन्ति. प्रदेशे प्रदेशे एव विभिन्न विभिन्नोपचारैः एव पूजा भवति. अहम् उत्कलदेशे या पूजा ग्रामीणक्षेत्रे भवति तस्य पर्वणः विषये मया एव सूचनारूपेण प्रदत्तम्. धन्यवादाः, नमो नमः.